नित्यम् दैवमात्मिकम् उत्तिष्ठोत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वजा उत्तिष्ठ कमलाकान्ता त्रैलोक्यम् मङ्गलम् कुरु उत्तिष्ठोत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वजा उत्तिष्ठ कमलाकान्ता त्रैलोक्यम् मङ्गलम् कुरु मातः समस्त जगताम् मधुकैटभारे वक्षो विहारिणि मनोहर दिव्यमूर्ते श्रीस्वामी निःश्रित जनप्रियदानशीले श्रीवेङ्कटेश दयिते तव सुप्रभातमरविन्दलोचने भवतु प्रसन्नमुखचन्द्रमण्डले विधिशङ्करेन्द्रमनिताभिरक्षिते वृषशैलनाथदयिते दयानिधे अत्र्यादिसप्तर्षयः समुपास्य सन्ध्या आकाशसिन्धुकमलानि मनोहराणि आदाय पादयुगमर्चयितुम् प्रपन्नाः शेषाद्रिशेखरविभो तव सुप्रभातम् पञ्चाननाभ्यवषण्मुखवासवाद्याः त्रैविक्रमादितरितम् विबुधास्तु वन्दे भाषापटिः पठति वासरशुद्धिमारात् शेषाद्रिशेखरविभो तव सुप्रभातम् ईश्वरा परमा कृष्णा सच्चिदानन्दविग्रह अनादिरादिर्गोविन्दः सर्वकारणकारणम् चिन्तामणिप्रकरसत्त्वसुकल्पवृक्षा लक्षावृतेषु सुरभिरभिपालयन्तम् लक्ष्मी सहस्रशतसम्भ्रमसेव्यमानम् गोविन्दमादिपुरुषम् तमहम् भजामि वेणुम् वनन्तमरविन्ददलायताक्षम् वर्गावतम् समचिदाम्बुदसुन्दराङ्गम् कन्दर्पकोटिकमनीयविशेषशोभम् गोविन्दमादिपुरुषम् तमहम् भजामि आलोलचन्द्रकलसत्वनमाल्यवंशी रत्नाङ्गदम् प्रणयकेलिकलाविलासम् श्यामम् त्रिमङ्गलवितम् नियतप्रकाशम् गोविन्दमादिपुरुषम् तमहम् भजामि अङ्गानि यस्य सकलेन्द्रियवृत्तिमन्ति पश्यन्ति पान्ति कलयन्ति चिरम् जगन्ति आनन्दचिन्मय सदुज्ज्वल विग्रहस्य गोविन्दमादिपुरुषम् तमहम् भजामि अद्वैतमच्युतमनादिमनन्तरूपम् आद्यम् पुराणपुरुषम् नवयौवनम् च वेदेषु दुर्लभमदुर्लभमात्मभक्तौ गोविन्दमादिपुरुषम् तमहम् भजामि पन्थासुकोटिशतवत्सरसम्प्रगम्यो वायोरथापि मनसो मुनिपुङ्गवानाम् सोऽप्यस्ति यत्प्रपदसीम्य विचिन्त्य तत्त्वे गोविन्दमादिपुरुषम् तमहम् भजामि एकोऽप्यसौ रचयितुम् जगदण्डकोटिम् यच्चक्तिरस्ति जगदण्डचयायनन्तः अण्डान्तरस्थपरमाणुचयान्तरस्थम् गोविन्दमादिपुरुषम् तमहम् भजामि यद्भावभावितधियो मनुजास्तथैव सम्प्राप्य रूपमहिमासनयानभूषाः सूक्तैर्यमेव निगमप्रतिशैस्तुवन्ति गोविन्दमादिपुरुषम् तमहम् भजामि आनन्दचिन्मयरसप्रतिभाविताभिः ताभिर्ययेव निजरूपतया कलाभिः गोलोक एव निवसत्यखिलात्मभूतो गोविन्दमादिपुरुषम् तमहम् भजामि प्रेमाञ्जनच्चुरितभक्तिविलोचनेन सन्तः सदैव हृदयेषु विलोकयन्ति यं श्यामसुन्दरमचिन्त्य गुणस्वरूपम् गोविन्दमादिपुरुषम् तमहम् भजामि रामादिमूर्तिषु कलानि यमेन तिष्ठन् नानावतारमकरोद्भुवनेषु किन्तु कृष्णस्वयं समभवत्परमः पुमान्यो गोविन्दमादिपुरुषम् तमहम् भजामि यस्य प्रभाप्रभवतो जगदण्डकोटि कोटिष्वशेषवसुधानि विभूतिभिन्नम्
तद्ब्रह्मनिष्कलमनन्तमशेषभूतम् गोविन्दमादिपुरुषं तमहं भजामि मायाह्यस्य जगदङ्गशतानि सूते त्रैगुण्यतद्विषयवेदविदायमाना सत्त्वाबलं विपरसत्त्वं विशुद्धसत्त्वम् Vaikuntha Ekadashi is an important festival of this temple. It is observed in all the Vishnu temples all over India. And it is an important festival that also reminds us that the goal of life is to prepare ourselves so that one day we will be able to enter the Vaikuntha Loka through the Vaikuntha Dwara. Shri Radha Krishna Chandra Bhagavan ki, Shri Lakshmi Narayana ki. Kamala kuchatuju kakumkumato niyadharunita tulanilatano Kamalayatalochana lokapate vijayi bhava venkata shailapate Sachaturmukha shanmukha panchamukha pramukha gila daivata maulimane Sharanagata vatsala saranidhe paripalaya mam vrisha shailapate Adhivelatayata madurvishahairανuvela kritairaparadashataihi Bharitam tvaritam vrishasailapate paraya kripaya paripahi hare Adhivenkatasaila-mudaramate janata-bhimatadi-kadanaratat Paradevataya gaditani-gamai kamaladayitana parandalaye Kalavenu-ravavashagopavathu shatakoti-vritasmara-koti-samat Prativallavikā-vimatātsukadāt-vasudeva-sutānna parankalaye Abhirama-gunāgaradāsharate jagadeka-dhanurdhara-dhīramade Raghunayaka-rama-ramesha-vibho varado bhavadeva-daya-jaladhe Avanītanaya-kamaniya-karam rajanīkara-chārumukhamburuham
रजनीचरराजतमो मिहिरं महनीयमहं रघुराममये सुमुखं सुहृदं सुलभं सुखदं स्वनुजं च सुखाय ममोघशरम्